इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम् प्रवाचिका ऋचा झा। आदौ मुख्य वार्ताः। प्रधानमंत्री नरेन्द्र मोदी रूस देशे आयोज्यमानं पूर्वी आर्थिक मंचस्य सत्रं आभासीय माध्यमेन संबोधितवान्। प्रधानमंत्री उक्तवान् यत् ऊर्जायाः क्षेत्रे भारत रूसयोः सहभागित्वं विश्वस्तरीये ऊर्जा विपण्याम् स्थिरताम् आनेतुं शक्ष्यति। उच्चतम न्यायालयेन राज्ये प्रतिदिनं कोरोना संक्रमणस्य विवर्धित संख्यां दृष्ट्वा एकादश कक्षायाः परीक्षाः आयोजयितुं केरल प्रशासनस्य निर्णयः प्रतिबन्धितः। अपि च अफगानिस्ताने तालिबानः अद्य नूतन अफगान प्रशासनस्य गठन विषये घोषणां करिष्यति। प्रियाः श्रोतारः, कोरोना महामारीं विरुध्य देशः ऐक्य भावनया युध्यते। संकटमिदं इदानीमपि पूर्णतो न दूरीभूतम्। अतः भवन्तः अपि अस्माभिः सह सुरक्षायाः उपायत्रयस्य संकल्पं स्वीकुर्वन्तु। मुखनासिकावरणं धारयन्तु, दैहिक दूरतां पालयन्तु, पाणिपादं च यथा समयं प्रक्षालयन्तु, औषधमपि समवधानतापि। अथ वार्ताः विस्तरेण। प्रधानमंत्री नरेन्द्र मोदी रूस देशे आयोज्यमानं पूर्वी आर्थिक मंचस्य सत्रं आभासीय माध्यमेन संबोधितवान्। प्रधानमंत्री उक्तवान् यत् ऊर्जायाः क्षेत्रे भारत रूसयोः सहभागित्वं विश्वस्तरीये ऊर्जा विपण्यां स्थिरताम् आनेतुं शक्ष्यति। पूर्वी आर्थिक मंचस्य पूर्ण सत्रं संबोधयन् श्रीमोदी उक्तवान् यत् भारत रूसौ गगनयान कार्यक्रमद्वारा आन्तरिक्षकीय अन्वेषणे सहभागिनौ स्तः। उभौ देशौ अन्ताराष्ट्रिय व्यापार वाणिज्याय उत्तरी समुद्री मार्गस्य उद्घाटनाय अपि सहभागिनौ भविष्यतः। प्रधानमंत्री उक्तवान् यत् राष्ट्रस्य सर्वाति बृहत्तमं जलपोत स्थानकं मजगांव डॉक लिमिटेड इत्याख्यं विश्वस्य कतिपयानां महत्वपूर्णानां वाणिज्यिक पोतानां निर्माणाय रूस देशस्य ज्वेज्दा इति वाणिज्यिक संघेन सह सहभागित्वं करिष्यति। उच्चतम न्यायालयेन एकादश कक्षायाः परीक्षाः आयोजयितुं केरल प्रशासनस्य निर्णयः प्रतिबन्धितः। राज्ये प्रतिदिनं कोरोना संक्रमणस्य विवर्धित संख्यां समालक्ष्य न्यायालयेन अयं निर्णयः श्रावितः। राज्यस्य सामान्य शिक्षा विभागेन सितम्बर मासस्य पञ्चदिनांकादारभ्य एकादश कक्षायाः परीक्षाः समायोजिताः आसन्। अभिभावकानां विद्यार्थिनां च कृते न्यायालयस्य अयं निर्णयः महत् सुखकरं विद्यते। यद्धि महामारी मध्ये साक्षात् परीक्षा स्वीकरणेन चिन्तितः आसन्। न्यायमूर्ति ए एम खानविलकर इत्येतत् पीठेन महामारीं समालक्ष्य विद्यार्थिनां सुरक्षा विषये विचारः नैव कर्तुं तत्रत्य प्रशासनस्य आलोचना कृता। भारते राष्ट्रव्यापी सूच्यौषध प्रयोगाभियानान्तर्गतं पञ्चषष्टिः लक्षाधिक सप्तषष्टिः कोटि कोरोना प्रतिरोधी सूच्यौषधानि जनेभ्यः प्रदत्तानि सन्ति। केन्द्रीय स्वास्थ्य मन्त्रालयेनोक्तं यत् अधुना यावत् प्रायः द्विपञ्चाशत् कोटि जनाः सूच्यौषधस्य प्रथममात्राम् अपि च पञ्चदश कोटि जनाः अस्य सूच्यौषधस्य द्वितीयमात्राम् अपि प्राप्तवन्तः। मन्त्रालयेन कथितं यत् ह्यः अष्टाशीतिः सहस्राधिक एकपञ्चाशत् लक्ष कोरोना प्रतिरोधी सूच्यौषधानि वितरितानि आसन्। तालिबानः नूतन अफगान प्रशासनस्य गठन विषये अद्य घोषणां करिष्यति। सूत्रानुसारेण इयं सूचना तालिबानस्य प्रवक्ता जबीउल्लाह मुजाहिदेन दत्ता यत् नवगठितस्य प्रशासनस्य घोषणा अद्य भविष्यति। सूत्रानुसारेण तालिबानस्य सह संस्थापकः मुल्ला अब्दुल गनी बरादरः नूतन प्रशासनस्य नेतृत्वं निभालयिष्यति। इति वार्ताः।